वाल्मीकि रामायणं युद्धकाण्डं स एकनवतितमः सर्गः। रुद्रक्लिन्नगात्रस्तु लक्ष्मणः शुभलक्षणः बभूव हृष्टः तं हत्वा शत्रुजेतारमाहवे। ततः स जाम्बवन्तं च हनुमन्तं च वीर्यवान् सन्निपत्य महातेजाः तांश्च सर्वान् वनौकसः आजगाम। ततः शीघ्रं यत्र सुग्रीवराघवौ विभीषणम् अवष्टभ्य हनुमन्तं च लक्ष्मणः ततो रामम् अभिक्रम्य सौमित्रिः अभिवाद्य च तस्थौ भ्रातृसमीपस्थः शक्रस्य इन्द्र अनुजः यथा निष्ठनन्निव च आगत्य राघवाय महात्मने आचचक्षे तदा वीरः घोरम् इन्द्रजितः वधं रावणेः तु शिरच्छिन्नं लक्ष्मणेन महात्मना न्यवेदयत रामाय। तदा हृष्टः विभीषणः श्रुत्वा एव तु महावीर्यः लक्ष्मणेन इन्द्रजित् वधं प्रहर्षमतुलं लेभे वाक्यं च इदम् उवाचः। साधु लक्ष्मण तुष्टो अस्मि कर्म च असुकरं कृतं रावणेः हि विनाशेन जितम् इति उपधारय। स तं शिरसि उपाग्राय लक्ष्मणं कीर्तिवर्धनं लज्जमानं बलात् स्नेहात् अङ्कमारोप्य वीर्यवान् उपवेश्य तम् उत्सङ्गे परिष्वज्य अवपीडितं भ्रातरं लक्ष्मणं स्निग्धं पुनः पुनः उदैक्षत शल्यसम्पीडितं शस्तं निःश्वसन्तं चित्तु लक्ष्मणं रामः तु दुःखसन्तप्तं तं तु निःश्वासपीडितं मूर्ध्नि च एनम् उपाग्राय भूयः संस्पृश्य च त्वरन् उवाच लक्ष्मणं वाक्यम् आश्वास्य पुरुषर्षभः कृतं परमकल्याणं कर्म दुष्करं कर्मणा अद्य मन्ये हते पुत्रे रावणं निहतं युधि अद्य अहं विजयी शत्रौ हते तस्मिन् दुरात्मने रावणस्य नृशंसस्य दिष्ट्या वीर त्वया रणे छिन्नः हि दक्षिणो बाहुः स हि तस्य व्यपाश्रयः विभीषण हनुमद्भ्यां कृतं कर्म महद्रणे अहोरात्रे हि त्रिभिः वीरः कथञ्चित् विनिपातितः निरमित्रः कृतः अस्मि अद्य निर्यास्यति हि रावणः बलव्यूहेन महता निर्यास्यति हि रावणः बलव्यूहेन महता श्रुत्वा पुत्रं निपातितं तं पुत्रवध संतप्तं निर्यान्तं राक्षसाधिपं बलेन आवृत्य महता निगरिष्यामि दुर्जयं त्वया लक्ष्मण नातेन सीता च पृथिवी च मे न दुष्प्रापा हते तस्मिन् शक्रजेतरि आहवे। स तं भ्रातरम् आश्वास्य परिष्वज्य च राघवः रामः सुषेणं मुदितः सम् आभाष्य इदम् अब्रवीत् विशल्यो अयं महाप्राज्ञ सौमित्रिः मित्रवत्सलः यथा भवति सुस्वस्थः तथा त्वं सम् उपाचर विशल्यः क्रियतां क्षिप्रं सौमित्रिः स विभीषणः ऋक्षवानरसैन्यानां शूराणां ध्रुवयोधिनां ये चापि अन्ये अत्र युध्यन्ति स शल्या व्रणिनः तथा ते अपि सर्वे प्रयत्नेन क्रियन्ते सुखिनः त्वया एव मुक्तः स रामेण महात्मा हरियूतपः लक्ष्मणाय ददौ नस्तः सुषेणः परम औषधं स तस्य गन्धमाग्राय विशल्यः सम् अपद्यत तदा निर्वेदनश्च एव संरूढव्रवण एव च विभीषणमुखानां च सुहृदां राघव आज्ञया सर्ववानरमुख्यानां चिकित्साम् अकरोत् ततः प्रकृतिमापन्नः हृतशल्यः गतक्लमः सौमित्रिः मुमुदे तत्र क्षणेन विगतज्वरः तदैव रामः प्लवगाधिपस्तथा विभीषणश्चक्षुर्पतिश्च वीर्यवान् अवेक्ष्य सौमित्रिमरोगमुत्थितं मुदा स सैन्या रुचिरं जगर्षिरे अपूजयत् कर्म स लक्ष्मणस्य सुदुष्करं दाशरथिः महात्मा बभूव हृष्टः युधि वानरेन्द्रः निशम्य च तं शक्रजितं निपातितम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 91तमः सर्गः। सीतारामाभ्यां नमः। 92तमः सर्गः। ततः पौलस्त्य सचिवाः श्रुत्वा च इन्द्रजितो वधम् आचचक्षुः अभिज्ञाय दशग्रीवाय सत्वराः युद्धे हतः महाराज लक्ष्मणेन तव आत्मजः विभीषणसहायेन मिषतां नः महाद्युतिः शूरः शूरेण संगम्य संयुगेषु अपराजितः लक्ष्मणेन हतः शूरः पुत्रः ते विबुध इन्द्रजित् गतः स परमान् लोकान् शरैः सन्तर्प्य लक्ष्मणं स तं प्रतिभयं श्रुत्वा वदं पुत्रस्य दारुणं घोरम् इन्द्रजितः संख्ये कश्मलं प्राविशत् महत् उपलभ्य चिरात्संज्ञां राजा राक्षसपुङ्गवः पुत्रशोकाकुलः दीनः विललाप आकुल इन्द्रियः हा राक्षसचमु मुख्य मम वत्स महाबल
जित्वा इन्द्रं कथम् अद्य त्वं लक्ष्मणस्य वशं गतः ननु त्वम् इषुभिः क्रुद्धः बिन्द्याः काल अन्तकौ अपि मन्दरस्यापि शृङ्गाणि किं पुनः लक्ष्मणं युधि अद्य वैवस्वतः राजा भूयः बहुमतः मम येन अद्य त्वं महाबाहो संयुक्तः कालधर्मणा एष पन्थाः सुयोधानां सर्व अमरगणेषु अपि यः कृते हन्यते भर्तुः स पुमान् स्वर्गं पृच्छति अद्य देवगणाः सर्वे लोकपाला महर्षयः हतम् इन्द्रजितं श्रुत्वा सुखं स्वप्स्यन्ति निर्भयाः अद्य लोकाः त्रयः कृष्णा पृथिवी च स कानना एकेन इन्द्रजिता हीना शून्या इव प्रतिभाति मे अद्य नैऋतकन्यानां शोष्यामि अन्तःपुरे रवं करेणुसङ्गस्य यथा निनादं गिरिगह्वरे यव्वराज्यं च लङ्कां च रक्षांसि च परन्तप मातरं मां च भार्याश्च क्व गतो असि विहायनः मम नाम त्वया वीर गतस्य यमसाधनं प्रेतकार्याणि विपरीते हि वर्तसे सा त्वं जीवति सुग्रीवे लक्ष्मणे च स राघवे मम शल्यम् अनुधृत्य क्व गतो असि विहायनः एवमादि विलाप आर्तं रावणं राक्षसाधिपम् आविवेश महान् कोपः पुत्रव्यसनसम्भवः प्रकृत्या कोपनं हि एनं पुत्रस्य पुनराधयः दीप्तं सन्दीपयामासुः गर्मे अर्कमिव रश्मयः ललाटे भृकुटिभिश्च सङ्गताभिः व्यरोचत युगान्ते सह नक्रैः तु महा ऊर्मिभिः इव उदधिः कोपात् विजृम्भमाणस्य वक्त्रात् व्यक्तमिव ज्वलन् उत्पपात स धूम अग्निः वृत्रस्य वदनाथिव स पुत्रवद सन्तप्तः शूरः क्रोधवशं गतः समीचे रावणः बुद्ध्या वैदेह्या रोचयद्वधं तस्य प्रकृत्या रक्ते क्रोधाग्निनापि च रावणस्य महाघोरे दीप्ते नेत्रे बभूवतुः घोरं प्रकृत्या रूपं तत् तस्य क्रोध अग्निमूर्छितं बभूव रूपं क्रुद्धस्य रुद्रस्य इव दुरासदं तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन् अश्रुबिन्दवः दीपाभ्यामिव दीप्ताभ्यां स अर्चिषः स्नेहबिन्दवः दन्तान् विदशतस्तस्य श्रूयते दशनस्वनः यन्त्रस्य आकृष्यमाणस्य मत्नतः दानवैरिव कालाग्निरिव संक्रुद्धः यां दिशम् अवैच्छत तस्यां भयत्रस्ताः राक्षसाः संविलिल्यरे तम् अन्तकम् इव क्रुद्धं चराचर चिकादिशुं वीक्षमाणं दिशः सर्वा राक्षसा न उपचक्रमुः ततः परमक्रुद्धः रावणः राक्षसाधिपः अब्रवीत् राक्षसां मध्ये संस्तम्भयिषुः आहवे मया वर्षसहस्राणि चरित्वा परमं तपः तेषु अवकाशेषु स्वयंभूः परितोषितः तस्य एव तपसः विष्ट्या प्रसादाच्च स्वयंभुवः न असुरेभ्यः न देवेभ्यः भयं मम कदाचन कवचं ब्रह्मदत्तं मे यदा आदित्यसमप्रभं देवासुरविमर्देषु न छिन्नं वज्रमुष्टिभिः तेन माम् अद्य संयुक्तं रतस्थं इह संयुगे प्रतीयात को अद्य माम् आजौ साक्षादपि पुरन्दरः यत्तदा अभिप्रसन्नेन शरं कार्मुकं महत् देवासुरविमर्देषु मम दत्तं स्वयंभुवा अद्य तूर्यशतैः भीमं धनुः उत्थाप्यतां मम रामलक्ष्मणयोः एव वदाय परम आहवे स पुत्रवद सन्तप्तः क्रूरः क्रोधवशं गतः समीक्ष्य रावणः बुद्ध्या सीतां हन्तुं व्यवस्यत प्रत्यवेक्ष्य तु ताम्राक्षः सुघोरः घोरदर्शनः दीनः दीनस्वरान् सर्वान् तान् उवाच निशाचरान् मायया मम वत्सेन वञ्चनार्थं वनौकसां किञ्चिदेव हतं तत्र सीता इयम् इति दर्शितं तदिदं तथ्यमेव अहं करिष्ये प्रियमात्मनः वैदेहीं नाशयिष्यामि क्षत्रबन्धुम् अनुव्रता नित्येव मुक्त्वा सचिवान् खड्गम् आशु परामृशत् उद्धृत्य गुणसम्पन्नं विमल अम्बर च वर्चसं निष्पपात स वेगेन स भार्यः सचिवैः वृतः रावणः पुत्रशोकेन भृशम् आकुलचेतनः संक्रुद्धः खड्गमादाय सहसा यत्र मैथिली व्रजन्तं राक्षसम्प्रेक्ष्य सिंहनादं विचुक्रुषुः ऊचुः च अन्योन्यम् आलिङ्ग्य संक्रुद्धं प्रेक्ष्य राक्षसम् अद्य एनं तौ उभौ दृष्ट्वा भ्रातरौ व्यतिष्यतः
लोकपालाः हि चत्वारः क्रुद्धेन अनेन निर्जिताः बहवः शत्रवः च अन्ये संयुगेषु अभिपातिताः त्रिषु लोकेषु रत्नानि भुङ्क्ते आहृत्य रावणः विक्रमे च बले चैव नास्ति अस्य सदृशो भुवि तेषां सञ्जल्पमानानां शोकवनिकां गताम् अभिदुद्राव वैदेहीं रावणः क्रोधमूर्छितः वार्यमाणः सुसंक्रुद्धः सुहृद्भिः हितबन्धुभिः हितबुद्धिभिः अभ्यधावत संक्रुद्धः खे ग्रहः रोहिणीमिव मैथिली रक्ष्यमाणा तु राक्षसीभिः अनिन्दिता ददर्श राक्षसंक्रुद्धं निस्त्रिंश वरधारिणं तं निशम्य स निस्त्रिंशं व्यथिता जनकात्मजा निवार्यमाणं बहुशः सुहृद्भिः अनिवर्तिनं सीता दुःखसमाविष्टा विलपन्तीम् इदमब्रवीत् यथा अयं माम् अभिक्रुद्धः सम् अभिद्रवति स्वयं वदिष्यति स नाथां माम् अनाथाम् इव दुर्मतिः बहुशश्चोदयामास भर्तारं माम् अनुव्रतां भार्या मम भवस्व इति प्रत्याख्यातः ध्रुवं मया सो अयं माम् अनुपस्थाने व्यक्तं नैराश्यम् आगतः क्रोधमोहसमाविष्टः व्यक्तं मां हन्तुमुद्यतः अथवा तौ नरव्याघ्रौ भ्रातरौ रामलक्ष्मणौ मन्निमित्तम् अनार्येण समरे अद्य निपातितौ भैरवः हि महान्नादः राक्षसानां सुतो मया बहूनामिह हृष्टानां तथा विक्रोशतां प्रियम् अहो धिङ् मन्निमित्तं अयं विनाशः राजपुत्रयोः अथवा पुत्रशोकेन अहत्वा रामलक्ष्मणौ विदमिष्यति मां रौद्रः राक्षसः पापनिश्चयः हनुमतः तु तद्वाक्यं न कृतं क्षुद्रया मया यदि अहं तस्य पृष्ठेन तदा आयासम् अनिर्जिता न अद्य एवम् अनुशोचेयं भर्तुः अङ्कगता सति मन्ये तु हृदयं तस्याः कौसल्यायाः फलिष्यति एकपुत्रा यदा पुत्रं विनष्टं शोष्यते युधि सा हि जन्म च बाल्यं च यौवनं च महात्मनः धर्मकार्याणि रूपं च रुदति संस्मरिष्यति निराशा निगते पुत्रे दत्वा श्राद्धम् अचेतना अग्निम् आवेक्ष्यते नूनम् अपो वापि प्रवेच्छति दिगस्तु कुब्जाम् असतीं मन्तरां पापनिश्चयां यन्निमित्तम् इमं शोकं कौसल्या प्रतिपत्स्यते इत्येवं मैथिलीं दृष्ट्वा विलपन्तीं तपस्विनीं रोहिणीम् इव चन्द्रेण विना ग्रहवशं गताम् एतस्मिन् अन्तरे तस्य अमात्यः शीलवान् शुचिः सुपार्श्वः नाम मेधावी रावणं राक्षसां वरं निवार्यमाणः सचिवैः इदं वचनमब्रवीत् कथं नाम दशग्रीव साक्षात् वैश्रवण अनुज हन्तुमिच्छसि वैदेहीं क्रोधात् धर्मम् अपास्य च वेदविद्याव्रतस्नातः सर्वकर्मनिरतः तथा स्त्रियः कस्मात् वदं वीर मन्यसे राक्षसेश्वर मैथिलीं रूपसम्पन्नां प्रत्यवेक्षस्व पार्थिव तस्मिन् एव सः अस्माभिः आगवे क्रोधम् उत्सृज अभ्युत्थानं त्वम् अद्य एव कृष्णपक्ष चतुर्दशी कृत्वा निर्याहि अमावास्यां विजयाय बलैः वृतः शूरो धीमान् रथी खड्गी रथप्रवरमास्थितः हत्वा दाशरथिं रामं भगवान् प्राप्स्यति मैथिलीं स तद्दुरात्मा सुहृदा निवेदितं वचस्सु धर्म्यं प्रतिगृह्य रावणः गृहं जगाम अथ ततश्च वीर्यवान् पुनः सभां च प्राययौ सुहृद्वृतः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 92तमः सर्गः सीतारामाभ्यां नमः 93तमः सर्गः स प्रविश्य सभां राजा दीनः परमदुःखितः निशसाद आसने मुख्य सिंहः क्रुद्धैव श्वसन् अब्रवीच स तान् सर्वान् बलमुख्यान् महाबलः रावणः प्राञ्जलिर्वाक्यं पुत्रव्यसनकर्षितः सर्वे भवन्तः सर्वेण हस्ति अश्वेन समावृताः निर्यान्तु रथसङ्गैश्च पदातैः च उपशोभिताः एकं रामं परिक्षिप्य समरे हन्तुमर्हत वर्षन्तः शरवर्षाणि प्रावृत्कालैव अम्बुदाः अथवा अहं शरैः तीक्ष्णैः भिन्नगात्रं महाकवे भवद्भिः श्वः निहन्तास्मि रामं लोकस्य पश्यतः इत्येतद्वाक्यमादाय राक्षसेन्द्रस्य राक्षसाः निर्ययुः ते रथैः शीघ्रैः नाना अनीकैश्च संयुताः परिगान् पट्टिशांश्चैव शरखड्गपरश्वदान् शरीर अन्तकरान् सर्वे चिक्षिभुः वानरान् प्रति वानराश्च ध्रुवान् शैलान् राक्षसान् प्रति चिक्षिभुः स सङ्ग्रामः महाभीमः सूर्यस्य उदयनं प्रति राक्षसा वानराणां च स्तुमिलः अपद्यत
ते गदाभिश्च चित्राभिः प्रासैः खड्गैः परश्रदैः अन्योन्यं समरे जग्नुः तदा वानरराक्षसाः एवं प्रवृत्ते संग्रामे हि अद्भुतं सुमखद्रजः रक्षसां वानराणां च शान्तं शोणितविस्रवैः मातङ्गरथकूलाश्च शरमत्स्या ध्वजद्रुमाः शरीर संघाटवहाः प्रसुस्रुः शोणित आपगाः ततस्ते वानराः सर्वे शोणित ओगपरिप्लुताः ध्वजवर्म रथान् अश्वान् नानाप्रकरणानि च आप्लुत्य समरे वानरेन्द्राः बभञ्जिरे केशान् कर्णललाटं च नासिकाश्च प्लवङ्गमाः रक्षसां दशनैः तीक्ष्णैः नखैश्चापि व्यकर्थयन् एकं राक्षसां संख्ये 100 वानरपुङ्गवाः अभ्यधावन्तफलिनं वृक्षं शकुनयो यथा तदा गदाभिः गुर्वीभिः प्रासैः खड्गैः परश्वदैः निर्जग्नुः वानरान् घोरान् राक्षसाः पर्वतोपमाः राक्षसैः वध्यमानानां वानराणां महाचमूः शरणं याता रामं दशरथात्मजं ततो रामः महातेजा धनुरादाय वीर्यवान् प्रविश्य राक्षसं सैन्यं शरवर्षं ववर्ष च प्रविष्टं तु तदा रामं मेघाः सूर्यमिव अम्बरे न अधिजग्मुः महाघोराः निर्दहन्तं शराग्निना कृतानि एव सुघोराणि रामेण रजनीचराः रणे रामस्य ददृशुः कर्माणि असुकराणि ते चालयन्तं महासैन्यं विदमन्तं महारथान् ददृशुस्ते न वैरामं वातं वनगतं यथा छिन्नं भिन्नं शरैः दग्धं प्रभग्नं शस्त्रपीडितं बलं रामेण ददृशुः न रामं शीघ्रकारिणं प्रहरन्तं शरीरेषु न ते पश्यन्ति राघवम् इन्द्रियार्थेषु तिष्ठन्तं भूतात्मानम् इव प्रजाः येष हन्ति गज अनीकं येष हन्ति महारथान् येष हन्ति शरैः तीक्ष्णैः पदातीन् वाजिभिः सह इति ते राक्षसाः सर्वे रामस्य सदृशान् रणे अन्योन्यं कुपिता जग्नुः सादृश्यात् राघवस्य तु न ते ददृशिरे रामं दहन्तम् अपि वाहिनीं मोहिताः परम अस्त्रेण गान्धर्वेण महात्मना ते तु रामसहस्राणि रणे पश्यन्ति राक्षसाः पुनः पश्यन्ति काकुत्स्थम् एकमेव महाकवे भ्रमन्तीं काञ्चनीं कोटिं कार्मुकस्य महात्मनः अलातचक्रप्रतिमं ददृशुस्ते न राघवं शरीरनाभि सत्वार्चिः शरारं नेमिकार्मुकं ज्याघोषतलनिर्घोषं तेजो बुद्धिगुणप्रभं दिव्य अस्त्रगुणपर्यन्तं निघ्नन्तं युधि राक्षसान् ददृशु रामचक्रं तत्कालचक्रमिव प्रजाः अनीकं 10,000 रथानां वातरमुसां 18,000 कुञ्जराणां तरस्विनां 14,000 आरोहणां च वाजिनां पूर्णे 100,000 द्वे राक्षसानां पदादिनां दिवसस्य 8 भागेन शरैः अग्निशिकोपमैः हतानि एकेन रामेण रक्षसां कामरूपिणां ते हत अश्वाः हत रथाः शान्ताः विमथितध्वजाः अभिपेतुः पुरीं लङ्कां हतशेषा निशाचराः हतैः गजपदाति अश्वैः तद्बभूव रणाजिरम् आक्रीडभूमिः क्रुद्धस्य रुद्रस्य इव महात्मनः ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः साधु साधु इति रामस्य तत्कर्मसम् अपूजयत् अब्रवीच तथा रामः सुग्रीवं प्रति अनन्तरं विभीषणं च धर्मात्मा हनुमन्तं च वानरं जाम्बवन्तं हरिश्रेष्ठं मैन्दं द्विविधमेव च एतदस्त्रबलं दिव्यं मम वा त्रयम्बकस्य वा निहत्यतां राक्षसराजवाहिनीं रामः तदा शक्रसमो महात्मा अस्त्रेषु शस्त्रेषु जितक्लमश्च संसूयते देवगणैः प्रहृष्टैः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 93तमः सर्गः सीतारामाभ्यां नमः 94तमः सर्गः तानि नागसहस्राणि स आरोहाणि च वाजिनां रथानां तु अग्निवर्णानां स ध्वजानां सहस्रशः राक्षसानां सहस्राणि गता परिगयोधिनां काञ्चनध्वजचित्राणां शूराणां कामरूपिणां निहतानि शरैः दीप्तैः तप्तकाञ्चनभूषणैः रावणेन प्रयुक्तानि रामेण अक्लिष्टकर्मणा दृष्ट्वा श्रुत्वा च सम्भ्रान्ता हतशेषा निशाचराः राक्षस्यः च समागम्य दीनाः चिन्तापरिप्लुताः विधवा हतपुत्राश्च क्रोशन्त्यः हतबान्धवाः राक्षस्यः सह संगम्य दुःखार्ताः पर्यदेवयन् कथं शूर्पणखा वृद्धा
कराला निर्णितोदरी आससाद वने रामं कन्दर्प समरूपिणं सुकुमारं महासत्वं सर्वभूतहिते रतं तं दृष्ट्वा लोकवद्या सा हीनरूपा प्रकामिता कथं सर्वगुणैः हीना गुणवन्तं महौजसं सुमुखं दुर्मुखी रामं कामयामासं राक्षसी जनस्य अस्य अल्पभाग्यत्वाद् बलिनी श्वेतमूर्धजा अकार्यम् अपहास्यं च सर्वलोकविगर्हितं राक्षसानां विनाशाय दूषणस्य करस्य च चकार अप्रतिरूपा सा राघवस्य प्रदर्शनं तन्निमित्तम् इदं वैरं रावणेन कृतं महत् वधाय सीता सा अनीता दशग्रीवेण रक्षसा न च सीतां दशग्रीवः प्राप्नोति जनकात्मजा बद्धं बलवता वैरम् अक्षय्यं राघवेण च वैदेहीं प्रार्थयानं तं विराधं प्रेक्ष्य राक्षसं हतं एकेन रामेण पर्याप्तं तन्निदर्शनं 14,000 रक्षसां भीमकर्मणां निगतानि जनस्थाने शरैः अग्निशिकोपमैः करश्च निगतः संख्ये दूषणत्रिशिराः तथा शरैः आदित्यसङ्काशैः पर्याप्तं तन्निदर्शनं हतः योजनबाहुश्च कबन्धः रुधिर अशनः क्रोधात् नादं नदन् सो अध पर्याप्तं तन्निदर्शनं जगान बलिनं रामः सहस्रनयन आत्मजं वालिनं मेरुसङ्काशं पर्याप्तं तन्निदर्शनं ऋष्यमुखे वसंश्चैव दीनः भग्नमनोरथः सुग्रीवः प्रापितो राज्यं पर्याप्तं तन्निदर्शनं धर्मार्थसहितं वाक्यं सर्वेषां रक्षसां हितं युक्तं विभीषणेन उक्तं मोहात् तस्य न रोचते विभीषणवचः कुर्याद् यदि स्म धनदानुजः श्मशानभूता दुःखार्ता न इयं लङ्का भविष्यति कुम्भकर्णं हतं श्रुत्वा राघवेण महाबलम् अतिकायं च दुर्मर्षं लक्ष्मणेन हतं तदा प्रियं च इन्द्रजितं पुत्रं रावणः न बुध्यते मम पुत्रः मम भ्राता मम भर्ता रणे हतः इत्येष श्रूयते शब्दः राक्षसीनां कुले कुले रथ अश्वनागाश्च हताः तत्र तत्र सहस्रशः रणे रामेण शूरेण हताश्चापि पदातयः रुद्रो वा यदि वा विष्णुः महेन्द्रो वा शतक्रतुः हन्तीनः रामरूपेण यदि वा स्वयम् अन्तकः हतप्रवीरा रामेण निराशा जीविते वयम् अपश्यन्त्यः भयस्य अन्तम् अनाथा विलपामहे रामहस्तादशग्रीवः शूरः दत्तमहावरः इदं वयं महाघोरं समुत्पन्नं न बुध्यते तं न देवा न गन्धर्वा न पिशाचा न राक्षसाः उपसृष्टं परित्रातुं शक्ता रामेण संयुगे उत्पातश्चापि दृश्यन्ते रावणस्य रणे रणे कथयन्ति रामेण रावणस्य निबर्हणं पितामहेन प्रीतेन देवदानवराक्षसैः रावणस्य अभयं दत्तं मनुष्येभ्यः न याचितं तद् इदं मानुषं मन्ये प्राप्तं निस्संशयं भयं जीवित अन्तकरं घोरं रक्षसां रावणस्य च पीड्यमानस्तु बलिना वरदानेन रक्षसा दीप्तैः तपोभिः विबुधाः पितामहम् अपूजयन् देवतानां हितार्थाय महात्मा वै पितामहः उवाच देवताः तुष्टः इदं सर्वाः महद्वचः अद्य प्रभृति लोकान् स्त्रीन् सर्वे दानवराक्षसाः भयेन प्रभृता नित्यं विचरिष्यन्ति शाश्वतम् देवतैः तु समागम्य सर्वैः च इन्द्रपुरोगमैः वृषध्वज त्रिपुरः महादेवः प्रतोषितः प्रसन्नः तु महादेवः देवान् एतद् वचो अब्रवीत् उत्पत्स्यति हितार्थं वो नारी रक्षश्चयावः एष देवैः प्रयुक्ता तु क्षुद्ध यथा दानवान् पुरा भक्षयिष्यति नः सर्वान् राक्षसग्नि रस रावणान् रावणस्य अपनीतेन दुर्विनीतस्य दुर्मतेः अयं निष्ठानकः घोरः शोकेन सम् अभिप्लुतः तं न पश्यामहे लोके यो नः शरणदः भवेत् राघवेण उपसृष्टानां कालेन इव युगक्षये नास्ति नः शरणं किञ्चित् भये महति तिष्ठतां दावाग्निवेष्टितानां हि करेणूनां यथा वने प्राप्तकालं कृतं तेन पौलस्तेन महात्मना यथ एव भयं दृष्टं तमेव शरणं गतः इतीव सर्वा रजनीचरस्त्रियः परस्परं परिरभ्य बाहुभिः विषेदुः आर्थ अतिभय अभिपीडिताः विनेदुः उच्चैश्च तदा सुदारुणम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 94तमः सर्गः सीतारामाभ्यां नमः 95तमः सर्गः
आर्तानां राक्षसीनां तु लङ्कायां वै कुले कुले रावणः करुणं शब्दं शुश्राव परिदेवितं स तु दीर्घं विनिश्वस्य मुहूर्तं ध्यानमास्थितः बभूव परमक्रुद्धः रावणः भीमदर्शनः सन्दर्श्य दर्शनैरोष्टं क्रोधसंरक्तलोचनः राक्षसैरपि दुर्दर्शः कालाग्निरिव मूर्तिमान् उवाच स समीपस्थान् राक्षसान् राक्षसेश्वरः क्रोध अव्यक्तकथः तत्र निर्दहन् निवचक्षुषा महोदरं महापाशं विरूपाक्षं च राक्षसं शीघ्रं वदत सैन्यानि निर्यात इति मम आज्ञया तस्य तद्वचनं श्रुत्वा राक्षसाः ते भयार्दिताः चोदयामासुः अव्यग्रान् राक्षसान् तान् नृपाज्ञया ते तु सर्वे तथा इति उक्त्वा राक्षसाः भीमदर्शनाः कृतस्वस्ति अयनाः सर्वे ते रण अभिमुखाः ययुः प्रतिपूज्य यथा न्यायं रावणं ते महारथाः तस्तुः प्राञ्जलयः सर्वे भर्तुः विजयकाङ्क्षिणः तथा उवाच प्रहस्य एतान् रावणः क्रोधमूर्छितः अद्य बाणैः धनुर्मुक्तैः युगान्त आदित्यसन्निभैः राघवं लक्ष्मणं चैव नेष्यामि यमसाधनं करस्य कुम्भकर्णस्य प्रहस्त इन्द्रजितः तथा करिष्यामि प्रतीकारम् अद्य शत्रु वदात् अहं नैव अन्तरिक्षं न दिशः न च द्यौः नापि सागराः प्रकाशत्वं गमिष्यन्ति मद्बाणजलदावृताः अद्य वानरमुख्यानां तानि यूतानि भागशः धनुषा शतजालेन वदिष्यामि पतत्रिणा अद्य वानरसैन्यानि रथेन पवन ओजसा धनुः समुद्रात् उद्भूतैः मतिष्यामि शर ऊर्मिभिः व्याकोश पद्मवक्त्राणि पद्मकेसर वर्चसाम् अद्य यूततटाकानि गजवत् प्रमथामि अहं सशरैः अद्य वदनैः संख्ये वानरयूतपाः मण्डयिष्यन्ति वसुधां स नालैः इव पङ्कजैः अद्य यूतप्रचण्डानां हरीणां द्रुमयोधिनां मुक्तेन एक इषिणा युद्धे वेत्स्यामि च शतं हतो भ्राता च येषां च तनयो हतः वदेन अद्य रिपोः तेषां करोमि अश्रुपरिमार्जनम् अद्य मद्बाणनिर्भिन्नैः प्रस्तीर्णैः गतचेतनैः करोमि वानरैः युद्धे यत्न आवेक्ष्यतलां महीम् अद्य काकाश्च गृध्राश्च ये च मांस अशिनः अपरे सर्वांस्तान् तर्पयिष्यामि शत्रुमांसैः शर आहतैः कल्प्यतां मे रथः शीघ्रं क्षिप्रम् आनीयतां धनुः अनुप्रयान्तो मां युद्धे ये अत्र शिष्टा निशाचराः तस्य तद्वचनं श्रुत्वा महापार्श्वः अब्रवीद्वचः बल अध्यक्षान् स्थितांस्तत्र बल संत्वर्यताम् इति बल अध्यक्षाः तु संयुक्ताः राक्षसान् तान् गृहे गृहे चोदयन्तः पर्ययुः लङ्कां लघुपराक्रमाः ततो मुहूर्तात् निष्पेतु राक्षसा भीमदर्शनाः नदन्तः भीमवदनाः नानाप्रहरणैः भुजैः असिभिः पट्टिशैः शूलैः गदाभिः मुसलैर्हलैः शक्तिभिः तीक्ष्णधाराभिः महद्भिः कूटमुद्गरैः यष्टिभिः विविधैः चक्रैः निशितैश्च परश्रदैः बिन्दिपालैः शतग्निभिः अन्यैश्चापि वर आयुधैः अथ अनयत् बल अध्यक्षाः चत्वारः रावणाज्ञया रथानां नियुतं स अग्रं नागानां नियुतत्रयम् अश्वानां शशिकोट्यस्तु खर उष्ट्राणां तथैव च पदातयस्तु असंख्याता जग्मुहूर्ते राजशासनात् बल अध्यक्षाश्च संस्थाप्य राज्ञः सेनां पुरस्थिताम् एतस्मिन् अन्तरे सूतः स्थापयामास तं रथं दिव्य अस्त्रवरसम्पन्नं नाना अलङ्कारभूषितं नाना आयुधसमाकीर्णं किङ्किणीजालसंयुतं नाना रत्नपरिक्षिप्तं रत्नस्तम्भैः विराजितं जाम्बूनदमयैश्चैव सहस्रकलशैः वृतं तं दृष्ट्वा राक्षसाः सर्वे विस्मयं परमं गताः तं दृष्ट्वा सहसा उत्थाय रावणः राक्षसेश्वरः कोटिसूर्यप्रतीकाशं ज्वलन्तम् इव पावकं धृतं सूतसमायुक्तं युक्त अष्टतुरगं रथम् आरुरोह तदा भीमं दीप्यमानं स्वतेजसा ततः प्रयातः सहसा राक्षसैः बहुभिः वृतः रावणः सत्त्वगाम्भीर्यात् धारयन्निव मेदिनीं ततश्च आसीत् महानादः तूर्याणां च ततस्ततः मृदङ्गैः पटकैः शङ्खैः कलहैः सह रक्षसाम् आगतः रक्षसां राजा छत्र चामरसंयुतः सीता अपहारी दुर्वृत्तः
ब्रह्मग्नः देवकण्टकः योद्धुं रघुवरेण इति शुश्रुवे करः ध्वनिः तेन नादेन मगता पृथिवी सम् अकम्पत तं शब्दं सह श्रुत्वा वानराः दुद्रुवुः भयात् रावणः तु महाबाहुः सचिवैः परिवारितः आजगाम महातेजा जयाय विजयं प्रति रावणेन अभ्यनिज्ञातौ महापार्श्वमहोदरौ विरूपाक्षश्च दुर्दर्शः रथान् आरुरुहुः तदा ते तु हृष्ट अभिनर्दन्तः बिन्दन्त इव मेदिनीं नादं घोरं विमुञ्चन्तः निर्ययुः जयकाङ्क्षिणः ततो युद्धाय तेजस्वी रक्षो गणबलैर्वृतः निर्ययौ उद्यत धनुः काल अन्तक यमोपमः तथा प्रजविता अश्वेन रथेन स महारथः द्वारेण निर्ययौ तेन यत्र तौ रामलक्ष्मणौ ततो नष्टप्रभः सूर्यः दिशश्च तिमिरावृताः द्विजाश्च नेदुः घोराश्च सञ्चचाल च मेदिनी ववर्ष रुधिरं देवः चस्कलुश्च तुरङ्गमाः ध्वज अग्रे न्यपतत् गृध्रः विनेदुश्च अशिवं शिवाः नयनं च अस्फुरत् वामो बाहुः अकम्पत विवर्णवदनश्च आसीत् किञ्चित् अभ्रश्यत स्वरः ततो निष्पततः युद्धे दशग्रीवस्य रक्षसः रणे निधनशंसीनि रूपाणि यथानि जज्ञिरे अन्तरिक्षात् पपात उल्काः निर्गात समनिस्वना विनेदुः अशिवा गृध्राः वायसैः अभिमिश्रिताः एतान् अचिन्तयन् घोरान् उत्पातान् समवस्थितान् निर्ययो रावणः मोहात् वधार्थं कालचोदितः तेषां तुरत घोषेण राक्षसानां महात्मनां वानराणामपि चमूः युद्धाय एव अभ्यवर्तत तेषां तु तुमुलं युद्धं बभूव कपिराक्षसाम् अन्योन्यम् आह्वयानानां क्रुद्धानां जयमिच्छतां ततः क्रुद्धः दशग्रीवः शरैः काञ्चनभूषणैः वानराणाम् अनेकेषु चकार कदनं महत् निकृष्टशिरसः केचिद् रावणेन बलीमुखाः केचिद् विच्छिन्नहृदयाः केचित् श्रोत्रविवर्जिताः निरुश्वासाः हताः केचित् पार्श्वेषु दारिताः केचिद् विभिन्नशिरसः केचित् चक्षुः विनाकृताः दशाननः क्रोधविवृत्तनेत्रः यतो अभ्येति रथेन संख्ये ततस्तस्य शरप्रवेगं सोढुं न शेकुः हरियूतपास्ते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे 95तमः सर्गः सीतारामाभ्यां नमः। 96तमः सर्गः तथा तैः कृत्तगात्रैस्तु दशग्रीवेण मार्गणैः बभूव वसुधा तत्र प्रकीर्णा हरिभिः तदा रावणस्य अप्रसख्यं तं शरसम्पातम् एकतः न शेकुः सहितुं दीप्तां पतङ्गाः ज्वलनं यथा ते अर्दिता निशितैर्बाणैः क्रोशन्तः विप्रदुद्रुवुः पावक अर्चिः समाविष्टाः दह्यमाना यथा गजाः प्लवङ्गानाम् अनेकानि महा अभ्राणीव मारुतः संययौ समरे तस्मिन् विदमन् रावणः शरैः कदनं तरसा कृत्वा राक्षसेन्द्रः मनोकसाम् आससाद ततो युद्धे त्वरितं राघवं रणे सुग्रीवः तान् कपीन् दृष्ट्वा भग्नान् विद्रावितान् रणे गुल्मे सुषेणं निक्षिप्य चक्रे युद्धे धृतं मनः आत्मनः सदृशं वीरं सतं निक्षिप्य वानरं सुग्रीवः अभिमुखं शत्रुं प्रतस्ते पादप आयुधः पार्श्वतः पृष्ठतश्च अस्य सर्वे वानरयूतपाः अनुजग्मुः महाशैलान् विविधांश वनस्पतीन् नरर्दयुधि सुग्रीवः स्वरेण महतामहान् पोथयन् विविधांश अन्यान् ममन्त उत्तमराक्षसान् ममर्द च महाकायः राक्षसान् वानरेश्वरः युगान्तसमये वायुः प्रवृद्धान् अगमानिव राक्षसानाम् अनेकेषु शैलवर्षमवर्षः अश्मवर्षं यथा मेघः पक्षिशङ्गेषु कानने कपिराजविमुक्तैस्तैः शैलवर्षैः तु राक्षसाः विकीर्णशिरसः पेतुः विकीर्णा इव पर्वताः अतः संक्षीयमाणेषु राक्षसेषु समन्ततः सुग्रीवेण प्रभग्नेषु नदत्सु च पतत्सु च विरूपाक्षः स्वकं नाम धन्वी विश्राव्य राक्षसः रथाद आप्लुत्य दुर्दर्शः गज स्कन्दम् उपारुहत स तं द्वीपम् अथ आरुह्य विरूपाक्षः महाबलः ननर्द भीम निर्ह्रादं वानरान् अभ्यधावत
सुग्रीवे स शरान् घोरान् विससर्ज चमूमुखे स्थापयामास च उद्विग्नान् राक्षसान् सम्प्रकर्षयन् सः अतिविद्धः शितैर्बाणैः कपीन्द्रः तेन रक्षसा चुक्रोश स महाक्रोधः वदे च अस्य मनोददे ततः पादमुद्धृत्य शूरः सम्प्रदनो हरिः अभिपत्य जगान अस्य प्रमुखे तं महागजं स तु प्रहार अभिगतः सुग्रीवेण महागजः उपासर्पद्धनुर्मात्रं निशसाद ननाद च गजातो मदितात् तूर्णम् अपक्रम्य स वीर्यवान् राक्षसः अभिमुखः शत्रुं प्रत्युद्गम्य ततः कपिम् आर्षवं चर्मं खड्गं च प्रगृह्य लघुविक्रमः भर्त्सयन्निव सुग्रीवम् आससाद व्यवस्थितं स हि तस्य अभिसंक्रुद्धः प्रगृह्य विपुलां शिलां विरूपाक्षस्य चिक्षेप सुग्रीवः जलदोपमां स तां शिलाम् आपतन्तीं दृष्ट्वा राक्षसपुङ्गवः अपक्रम्य सुविक्रान्तः खड्गेन प्राहरत्तथा तेन खड्गप्रहारेण राक्षसा बलिनाहतः मुहूर्तम् अभवत् भूमौ विसज्ञः इव वानरः सहसा स तदा उत्पत्य राक्षसस्य महाहवे मुष्टिं संवर्त्य वेगेन पातयामास वर्चसि मुष्टिप्रहार अभिगतः विरूपाक्षः निशाचरः तेन खड्गेन संक्रुद्धः सुग्रीवस्य चमूमुखे कवचं पातयामास पद्भ्याम् अभिगतः अपतत् स उत्थाय पतितः कपिः तस्य व्यसर्जयत् तलप्रहारम् अशनेः समानं भीमनिस्वरं तलप्रहारं तद्रक्षकः सुग्रीवेण समुद्यतं नैपुण्यान् मोचयित्वा येन मुष्टिना उरसि ताडयत् ततस्तु संक्रुद्धतरः सुग्रीवः वानरेश्वरः मोक्षितं च आत्मनः दृष्ट्वा प्रहारं तेन रक्षसा स ददर्श अन्तरं तस्य विरूपाक्षस्य वानरः ततो अन्यं पातयत् क्रोधात् शङ्खदेशे महातलं महेन्द्र अशनिकल्पेन तलेन अभिहतः शिथौ पपादरुधिरक्लिन्नः शोणितं हि सम् उद्गिरन् स्रोतोभ्यस्तु विरूपाक्षः जलं प्रस्रवणादिव विवृत्तनयनं क्रोधात् सफेनं रुधिर आप्लुतं ददृशुस्ते विरूपाक्षं विरूप अक्षतरं कृतं स्फुरन्तं परिवर्तन्तं पार्श्वेन रुधिर उच्चितं करुणं च विनर्दन्तं ददृशुः कपयोर्रिपुं तथा तु तौ संयति सम्प्रयुक्तौ तरस्विनौ वानरराक्षसानां भलार्णवौ स्वनतुः च भीमौ महार्णवौ द्वौ इव भिन्नसेतु विनाशितं प्रेक्ष्य विरूपनेत्रं महाबलं तं हरिपार्थिवेन भलं समेतं कविराक्षसानाम् उद्वृत्त गंगा प्रतिमं बभूव इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये षण्णवतितमः सर्गः सीतारामाभ्यां नमः। सप्तनवतितमः सर्गः हन्यमाने बले तूर्णम् अन्योन्यं ते महामृदे सरसीव महाघर्मे सु उपक्षीणे बभूवधुः स्वबलस्य तु घातेन विरूपाक्ष वदेन च बभूव द्विगुणं कृतः रावणः राक्षसाधिपः प्रक्षीणं स्वबलं दृष्ट्वा वद्यमानं वलीमुखैः बभूव अस्य व्यथा युद्धे दृष्ट्वा दैव विपर्ययम् उवाच च समीपस्थं महोदरम् अनन्तरम् अस्मिन् काले महाबाहो जयाशा त्वयि मे स्थिता जहि शत्रुचमूं वीर दर्शय अद्य पराक्रमं भर्तृपिण्डस्य कालो अयं निर्वेष्टुं साधु युध्यताम् एवमुक्तः तथा इति उक्त्वा राक्षसेन्द्रः महोदरः प्रविवेश अरिसेनां स पतङ्ग इव पावकम् ततः स कदनं चक्रे वानराणां महाबलः भर्तृवाक्येन तेजस्वी स्वेन वीर्येण चोदितः वानराश्च महासत्त्वाः प्रगृह्य विपुलाशिलाः प्रविश्य अरिबलं भीमं जग्नुहूते सर्वराक्षसान् महोदरः सुसंक्रुद्धः शरैः काञ्चनभूषितैः चिच्छेद पाणिपादोरु वानराणां महाहवे ततस्ते वानराः सर्वे राक्षसैः अर्दिताभृशं दिशो दश धृता केचित् सुग्रीवम् आश्रिताः प्रभग्नं समरे दृष्ट्वा वानराणां महाबलम् अभिदुद्राव सुग्रीवः महोदरम् अनन्तरं प्रगृह्य विपुलं घोरां महीधर समां शिलां चिक्षेप स महातेजाः तद्ददाय हरीश्वरः तामापतन्तीं सहसां शिलां दृष्ट्वा महोदरः असम्भ्रान्तः ततो बाणैः निर्बिभेद दुरासदां रक्षसा तेन बाणौ ओगैः निकृत्ता सा सहस्रदा निपपात सदा भूमौ गृध्रचक्रम् इव आकुलं तां तु भिन्नां शिलां दृष्ट्वा सुग्रीवः क्रोधमूर्छितः सालमुत्पाट्य चिक्षेप तं स चिच्छेद न एकदा शरैश्च विददार येनं शूरः परबल अर्दनः स ददर्श ततः क्रुद्धः परिगं पातितं भुवि आविद्य तु
तं दीप्तं परिगं तस्य दर्शयन् परिगेण उग्रवेगेन जगान अस्य हयोत्तमान् तस्माद् हतहयात् वीरः सो अवप्लुत्य महारथात् गदां जग्राह संक्रुद्धः राक्षसो अथ महोदरः गदा परिगहस्तौ तौ द्युति वीरौ समयीयतुः नर्दन्तौ गोवृषप्रख्यौ गणौ इव स विद्युतौ ततः क्रुद्धः गदां तस्मै चिक्षेप रजनीचरः ज्वलन्तीं भास्कर आभासां सुग्रीवाय महोदरः गदां तां सुमहाघोरामापतन्ते महाबलः सुग्रीवः रोषताम्राक्षः समुद्यम्य महाहवे आजगान गदां तस्य परिगेण हरीश्वरः पपाततरसा भिन्नः परिगः तस्य भूतले ततो जग्राह तेजस्वी सुग्रीवः वसुधातलात् आयसं मुसलं घोरं सर्वतो हेमभूषितं स तम् उद्यम्य चिक्षेप सो अपि अस्य प्राक्षिपत् गदां भिन्नौ अन्योन्यमासाद्य पेततुः तौ महीतले ततो भिन्नप्रहरणौ मुष्टिभ्यां तौ समीयतुः तेजोबलसमाविष्टौ दीप्तौ इव हुताशनौ जग्नतुः तौ तदा अन्योन्यं नदन्तौ च पुनः तलैश्च अन्योन्यमासाद्य पेततुश्च महीतले उत्पेततुः तदा पुतूर्णं जग्नतुः च परस्परं भुजैश्चिक्षिपतुः वीरौ अन्योन्यम् अपराजितौ जग्मतुः तौ श्रमं वीरौ बाहुयुद्धे परन्तवौ आजहार तदा खड्गम् अदूरपरिवर्तिनं राक्षसचर्मणा सार्धं महावेगः महोदरः तथैव स महाखड्गं चर्मणा पातितं सः जग्राह वानरश्रेष्ठः सुग्रीवः वेगवत्तरः ततो रोषपरीताङ्गौ नदन्तौ अभ्यधावताम् उद्यत असीरणे हृष्टौ युधि शस्त्रविशारदौ दक्षिणं मण्डलं च उभौ सुतूर्णं सम्परीयतुः अन्योन्यम् अभिसंक्रुद्धौ जये प्रणिहितौ उभौ स तु शूरः महावेगः वीर्यशाली महोदरः महावर्मणि तं खड्गं पातयामास दुर्मतिः लग्नम् उत्कर्षतः खड्गेन कपिकुञ्जरः जहार सशिरस्त्राणं कुण्डल उपगतं शिरः निकृत्त शिरसः तस्य पतितस्य महीतले तद्बलं राक्षसेन्द्रस्य दृष्ट्वा तत्र न दृश्यते हत्वा तं वानरैः सार्धं ननादमुदितो हरिः चुक्रोध च दशग्रीवः बभो हृष्टश्च राघवः विषण्णवदना सर्वे राक्षसा दीनचेतसः विद्रवन्ति ततः सर्वे भयवित्रस्तचेतसः महोदरं तं विनिपात्य भूमौ महागिरेः कीर्णमिव एकदेशं सूर्यात्मजः तत्र राजलक्ष्म्या सूर्यः तेजोभिः इव अप्रदृश्य अत विजयम् अवाप्य वानरेन्द्रः समरमुखे सूरसिद्ध यक्षसङ्गैः अवनितलगतैश्च भूतसङ्गैः हर्षसमाकुलितैः निरीक्ष्यमाणः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सप्तनवतितमः सर्गः सीतारामाभ्यां नमः। अष्टनवतितमः सर्गः महोदरे तु निगते पार्श्वः महाबलः सुग्रीवेण समीक्ष्य अथ क्रोधात् सम्रक्तलोचनः अङ्गदस्य चमूं भीमां क्षोभयामास मार्गणैः स वानराणां मुख्यानाम् उत्तम अंगानि राक्षसः पातयामास कोपे कायेभ्यः फलं वृन्थादिव अनिलः केषाञ्चित् ईशुभिः बाहुं शिच्छेद अथ स राक्षसः वानराणां सुसम्रब्धः पार्श्वं केषाञ्चित् आक्षिपत् ते अर्दिताः बाणवर्षेण महापार्श्वेन वानराः विषादविमुखाः सर्वे बभूः गतचेतसः निशम्य बलिम् उद्विग्नम् अङ्गदः राक्षस अर्दितं वेगं चक्रे महावेगः समुद्र इव पर्वसो आयसं परिगं गृह्य सूर्यरश्मिसमप्रभं समरे वानरश्रेष्ठः महापार्श्वे न्यपातयत् स तु तेन प्रकारेण महापार्श्वः विचेतनः स सूतः स्यन्दनात् तस्मात् विसज्ञश्च आपतद्भुवि तस्य रुक्षराजः तेजस्वी नील अञ्जनचयोपमः निष्पत्य सुमहावीर्यः स्वयूथान् मेघसन्निभात् प्रगृह्य गिरिशृङ्गाभ्यां कृतः स विपुलां शिलाम् अश्वान् जगान तरसा बभञ्ज स्यन्दनं च तम्
मुहूर्तात् लब्धसंज्ञस्थो महापार्श्वः महाबलः अङ्गदं बहुभिः बाणैः भूयस्तं प्रत्यविद्यत जाम्बवन्तं त्रिभिः बाणेन आजगानस्तनान्तरे ऋक्षराजं गवाक्षं च जगान बहुभिः शरैः गवाक्षं जाम्बवन्तं च स दृष्ट्वा शरपीडितौ जग्राहपरिगं घोरम् अङ्गदः क्रोधमूर्छितः तस्य अङ्गदः सरोष अक्षः राक्षसस्य तम् आयसं दूरस्थितस्य परिगं रविरश्मि समप्रभम् द्वाभ्यां भुजाभ्यां संगृह्य भ्रामयित्वा च वेगवत् महापार्श्वस्य चिक्षेप वदार्थं वालिनः सुतः स तु क्षिप्तः बलवता परिगः तस्य रक्षसः धनुश्च शरं हस्तात् शिरस्त्राणं च पातयत् तं समासाद्य वेगेन वालिपुत्रः प्रतापवान् तलेन अभ्यहनत् क्रुद्धः कर्णमूले सकुण्डले स तु क्रुद्धः महावेगः महापार्श्वः महाद्युतिः खरेण एकेन जग्राह सुमहान्तं परश्वदं तं तैलदौतं विमलं शैलसारमयं दृढं राक्षसः परमक्रुद्धः वालिपुत्रे नपातयत् तेन वामांसफलके वृषं प्रत्यवपातितम् अङ्गदः मोक्षयामास स रोषः स परश्वदं स वीरः वज्रसङ्काशम् अङ्गदः मुष्टिमात्मनः संवर्तयत् सुसंकृतः पितुः तुल्यपराक्रमः राक्षसस्य स्तन अभ्यासे मर्मज्ञः हृदयं प्रति इन्द्र अशनि समस्पर्शं स मुष्टिं विन्यपातयत् तेन तस्य विधिपातेन राक्षसस्य महामृदे पपाल हृदयं च अस्य स पपात हतो भुवि तस्मिन् विनिहते भूमौ तत्सैन्यं सम्प्रचक्षुभे अभवच्च महान् क्रोधः समरे रावणस्य तु वानराणां प्रकृष्टानां सिंहनादः सुपुष्कलः स्फोटयन्निव शब्देन लङ्का स अट्टालगोपुरं सह इन्द्रेण एव देवानां नारदः सम् अभवन्महान् अत इन्द्रशत्रुः त्रिदशालयानां वनौकसां चैव महाप्रनादं श्रुत्वा सरोषं युधिराश्च सेन्द्रः पुनश्च युद्ध अभिमुखो अवस्थिते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 98तमः सर्गः सीतारामाभ्यां नमः। 19शततमः सर्गः महोदर महापाशो हतौ दृष्ट्वा स रावणः तस्मिंश्च निहते वीरे विरूपाचे महाबले आविवेश महान् क्रोधः रावणं तु महामृदे सूतं संचोदयामास वाक्यं च इदमुवाचः निहतानाम् अमात्यानां रुद्धस्य नगरस्य च दुःखमेव अपनेष्यामि हत्वा तौ रामलक्ष्मणौ रामवृक्षं रणे हन्मि सीतापुष्पफलप्रदं प्रशाकायस्य सुग्रीवः जाम्बवान् कुमुदः नलः द्विविधश्चैव मैन्दश्च अङ्गदः गन्धमादनः हनुमांश्च सुषेणश्च सर्वे च हरियूतपाः स दिशो दश घोषेण रथस्य अतिरथः महान् नादयन् प्रययौ तूर्णं राघवं च अभ्यधावत् पूरिता तेन शब्देन स नदीगिरिकानना सञ्चचाल मही सर्वा त्रस्त सिंहमृगद्विजा तामसं सुमहाघोरं चकार अस्त्रं सुदारुणं ददाह कपीन् सर्वाः ते प्रपेतुः समन्ततः उत्पपात रजो भूमौ तैः भग्नैः सम्प्रदावितैः न हि तत्सहितुं शेकुः ब्रह्मणा निर्मितं स्वयं तानि अनेकानि रावणस्य शरोत्तमैः दृष्ट्वा भग्नानि शतशः राघवः पर्यवसितः ततो राक्षसशार्दूलः विद्राव्य खनिवाहिनीं स ददश ततो रामं तिष्ठन्तम् अपराजितं लक्ष्मणेन सगभ्राता विष्णुना वासवं यथा आलिकन्तम् इव आकाशम् अवष्टभ्य महद्धनुः पद्मपत्रविशालाक्षं दीर्घबाहुम् अरिन्दमं ततो रामः महातेजाः सौमित्री सहितः बलि वानरांश्च रणे भग्नान् आपतन्तं च रावणं समीक्ष्य राघवः कृष्णः मध्ये जग्राह कार्मुकं विस्फारयितुम् आरेभे ततः स धनुरुत्तमं महावेगं महानादं निर्बिन्दन् इव मेदिनीं रावणस्य च बाणओगैः रामविस्फारितेन च शब्देन राक्षसाघातेन पेतुश्च शतशः तदा तयोः शरपदं प्राप्य रावणः राजपुत्रयोः स बभौ च यथा राघुः समीपे शशिसूर्ययोः तम् इच्छन् प्रथमं योद्धुं लक्ष्मणः निशितैः शरैः मुमोच धनुरायम्य शरान् अग्निशिखोपमान् तान् मुक्तमात्रान् आकाशे लक्ष्मणेन धनुष्मता बाणान्
बाणैः महातेजा रावणः प्रत्यवारयत् एकमेकेन बाणेन त्रिभिः त्रीन् दशभिर्दश लक्ष्मणस्य प्रचिच्छेद दर्शयन् पाणिलाघवम् अभ्यतिक्रम्य सौमित्रिं रावणः समितिञ्जयः आससाद रणे रामं स्थितं शैलमिव अपरं स राघवं समासाद्य क्रोधसंरक्तलोचनः विसृजत् शरवर्षाणि रावणः राक्षसेश्वरः शरगदाराः ततो रामः रावणस्य धनुश्च्युताः दृष्ट्वा एव आपतिताः शीघ्रं बल्लान् जग्राह सत्वरं तान् शर ओगान् ततो बल्लैः तीक्ष्णैः चिच्छेद राघवः दीप्यमानान् महाघोरान् शरान् आशीविशोपमान् राघवः रावणं तूर्णं रावणः राघवं तथा अन्योन्यं विविधैः तीक्ष्णैः शरवर्षैः ववर्षतुः चेरतुश्च चिरं चित्रं मण्डलं सव्यदक्षिणं बाणवेगात् सम् उत्क्षिप्तौ अन्योन्यम् अपराजितौ तयोः भूतानि वित्रेषु युगवत् प्रयुध्यतोः रौद्रयोः सायकमुचोः यम अन्तक निकाशयोः सततं विविधैः बाणैः बभूव गगनं तदा गणैः इव आतप अपाये विद्युत्माला समाकुलैः गवाक्षितम् इव आकाशं बभूव शरवृष्टिभिः महावेगैः सुतीक्ष्ण अग्रैः गृध्रपत्रैः सुवाजितैः शर अन्धकारम् आकाशं चक्रतुः परमं तदा गते अस्तं तपने चापि महामेघौ इव उत्थितौ तयोः अभूत् महायुद्धम् अन्योन्य वधकाङ्क्षिणोः अनासाध्यम् अचिन्त्यं च वृत्रवासवयोरिव उभौ हि परम विश्वासौ उभौ युद्धविशारदौ उभौ अस्त्रविदां मुख्यौ उभौ युद्धे विचेरतुः उभौ हि येन व्रजतः तेन शर ऊर्मयो वायुना विद्धा जग्मुः सागरयोरिव ततः संसक्तहस्तस्तु रावणः लोकरावणः नाराचमालां रामस्य ललाटे प्रत्यमुञ्चत रौद्रचापप्रयुक्तां तां नीलोत्फलदलप्रभां शिरसा आधारयत् रामः न व्यथाम् अभ्यपद्यत अथ मन्त्रान् अपि जपन् रौद्रम् अस्त्रम् उदीरयन् शरान् भूयः समादाय रामः क्रोधसमन्वितः मुमोच च महातेजः चापम् आयम्य वीर्यवान् तान् शरान् राक्षसेन्द्राय चिक्षेप अच्छिन्नसायकः ते महामेघसङ्काशे कवचे पतिताः शराः अवध्ये राक्षसेन्द्रस्य न व्यथां जनयन् तदा पुनरेव अथ तं रामः रथस्थं राक्षसाधिपं ललाटे परम अस्त्रेण सर्व अस्त्रकुशलो अभिनत् ते भित्त्वा बाणरूपाणि पञ्चशीर्ष इव उरगाः श्वसन्तः विविशुगो भूमिं रावणप्रतिकूलिताः निहत्य राघवस्य अस्त्रं रावणः क्रोधमूर्छितः आसुरं सुमहाघोरम् अस्त्रं प्रादुश्चकारसः सिंहव्याघ्रमुखांश्चापि कङ्गकोखमुखानपि गृध्रश्येन मुखांश्चापि शृगालवदनांस्तथा ईहामृगमुखांश्चापि व्याधित आस्यान् भयावहान् पञ्चास्यान् लेलिहानांश्च ससर्ज निशितान् शरान् खरमुखांश्च अन्यान् वराहमुखसंश्रितान् श्वान कुक्कुट वक्त्रांश्च मकर आशीविशाननान् एतांश अन्यांश मायाभिः ससर्ज निशितान् शरान् रामं प्रति महातेजाः क्रुद्धः सर्प इव श्वसन् आसुरेण समाविष्टः सः अस्त्रेण रघुपुङ्गवः ससर्ज अस्त्रं महोत्साहं पावकं पावकोपमः अग्निदीप्तमुखान् बाणान् तत्र सूर्यमुखानपि चन्द्रार्धचन्द्रवक्त्रांश्च धूमकेतुमुखानपि ग्रहनक्षत्रवर्णांश्च महा उल्कामुखसंस्थितान् विद्युज्जिह्वा उपमांश्चापि ससर्ज विविधान् शरान् ते रावणशराघोराः राघव अस्त्रसमाहताः विलयं जग्मुः आकाशे जग्नुश्चैव सहस्रशः तदस्त्रं निगतं दृष्ट्वा रामेण अक्लिष्टकर्मणा ह्रष्टानेदुः ततः सर्वे कपयः कामिरूपिणः सुग्रीव अभिमुखा वीराः सम्परिक्षिप्य राघवं ततः तदस्त्रं विनिहत्य राघवः प्रसह्य तद्रावण बाहुनिसृतं मुदान्वितः दाशरथिः महात्मा विनेदुः उच्चैः मुदिता कपीश्वराः इति श्रीश्रीमद्रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे एकोनशततमः सर्गः सीतारामाभ्यां नमः। शततमः सर्गः तस्मिन् प्रतिहते अस्त्रे तु रावणः राक्षसाधिपः क्रोधं च द्विगुणं चक्रे क्रोधात्
च अस्त्रम् अनन्तरं मयेन विहितं रौद्रम् अन्यद् अस्त्रं महाद्युतिः उत्सृष्टं रावणः भीमं राघवाय प्रचक्रमे ततः शूलानि निश्चेरुः गदाश्च मुसलानि च कार्मुकात् दीप्यमानानि वज्रसाराणि सर्वशः मुद्गराः कूटपाशाश्च दीप्ताश्च अशनयः तथा निष्पेदुः विविधाः तीक्ष्णाः वाता इव युगक्षये तदस्त्रं राघवः श्रीमान् उत्तम अस्त्रविदाम्बरः जगान परम अस्त्रेण गान्धर्वेण महाद्युतिः तस्मिन् प्रतिहते अस्त्रे तु राघवेण महात्मना रावणः क्रोधतां राक्षसः सौरम् अस्त्रम् उदीरयत् ततश्चक्राणि निष्पेदुः भास्वराणि महान्ति च कार्मुकात् भीमवेगस्य दशग्रीवस्य धीमतः तैः आसीत् गगनं दीप्तं सम्पतद्भिः समन्ततः पतद्भिश्च दिशो दीप्ताः चन्द्रसूर्यग्रहैरिव तानि चिच्छेदबाणओघैः चक्राणि तु स राघवः आयुधानि च चित्राणि रावणस्य चमूमुखे तदा अस्त्रं तु हतं दृष्ट्वा रावणः राक्षसाधिपः विव्याध दशभिः बाणैः रामं सर्वेषु मर्मसु स विद्धः दशभिः बाणैः महाकार्मुकनिःसृतैः रावणेन महातेजा न प्राकम्पद राघवः ततो विव्याध गात्रेषु सर्वेषु समितिञ्जयः राघवः तु सुसंक्रुद्धः रावणं बहुभिः शरैः एतस्मिन् अन्तरे क्रुद्धः राघवस्य अनुजो बलि लक्ष्मणः सायकान् सप्त जग्राह परवीरः तैः सायकैः महावेगैः रावणस्य महादितिः ध्वजं मनुष्यशीर्षं तु तस्य चिच्छेद न एकदा सारथेः चापि बाणेन शिरः ज्वलितकुण्डलं जहार लक्ष्मणः श्रीमान् नैऋतस्य महाबलः तस्य बाणैश्च चिच्छेद धनुः गजकर उपमं लक्ष्मणः राक्षसेन्द्रस्य पञ्चभिः निशितैः तदा नीलमेघनिभांश अस्य सद् अश्वान् पर्वतोपमान् जगान आप्लुत्य गतया रावणस्य विभीषणः कथ अश्वात् तु तदा वेगात् अवप्लुत्य महारथात् कोपम् आहारय तीव्रं भ्रातरं प्रति रावणः ततः शक्तिं महाशक्तिः प्रदीप्ताम् अशनीमिव विभीषणाय चिक्षेपः राक्षसेन्द्र प्रतापवान् अप्राप्तामेव तां बाणैः त्रिभिः चिच्छेद लक्ष्मणः अथ उदतिष्ठत् सन्नादः वानराणामहारणे सम्पपात त्रिधा चिन्ना शक्तिः काञ्चनमालिनी सा विस्फुलिङ्गा ज्वलिता महा उल्केव द्विवश्च्युता ततः सम्भाविततरां कालेन अपि दुरासदां जग्राह विपुलां शक्तिं दीप्यमानां स्वतेजसा सा वेगिता बलवता रावणेन दुरात्मना जज्वालसु महातेजा दीप्त अशनि समप्रभा एतस्मिन् अन्तरे वीरः लक्ष्मणः तं विभीषणं प्राणसंशयम् आपन्नं तूर्णम् अभ्यवपद्यथ तं विमोचयितुं वीरः चापमायम्य लक्ष्मणः रावणं शक्तिहस्तं वै शरवर्षैः अवाकिरत् कीर्यमाणः शर ओगेन विसृष्टेन महात्मना न प्रहर्तुं मनश्चक्रे विमुखीकृत विक्रमः मोक्षितं भ्रातरं दृष्ट्वा लक्ष्मणेन स रावणः लक्ष्मण अभिमुखः तिष्ठन् इदं वचनमब्रवीत् मोक्षितः ते बलश्लाघिन् यस्माद् एवं विभीषणः विमुच्य राक्षसं शक्तिः त्वयि इयं विनिपात्यते एषा ते हृदयं भित्त्वा शक्तिलोहितलक्षणा मद्बाहुपरिग उत्सृष्टा बाणान् आधाय यास्यति इत्येव मुक्ता तां शक्तिम् अष्टघण्टां महास्वनां मयेन माया विहिताम् अमोघं शत्रुघातिनीं लक्ष्मणाय समुद्दिश्य ज्वलन्तीमिव तेजसा रावणः परमक्रुद्धः चिक्षेप स ननाद च साक्षिप्ता भीमवेगेन वज्र अशनि समस्वना शक्तिः अभ्यपदद्वेगात् लक्ष्मणं रणमूर्धनि ताम् अनुव्याहरत् शक्तिम् आपतन्तीं स राघवः स्वस्ति अस्तु लक्ष्मणाय इति मोगा भव कथ उद्यमा रावणेन रणे शक्तिः क्रुद्धेन आशीविशोपमा मुक्ता आशूरस्य अभीतस्य लक्ष्मणस्य ममज्ज सा न्यपतत्सा महावेगा लक्ष्मणस्य महा उरसी जिह्वा उरगराजस्य दीप्यमाना महाद्युतिः ततो रावणवेगेन सुदूरम् अवगाडया शक्त्या विभिन्नहृदयः पपात भुवि लक्ष्मणः तद् अवस्थं समीपस्थः लक्ष्मणं प्रेक्ष्य राघवः भ्रातृस्नेहात् महातेजा विषण्णहृदयः अभवत् स मुहूर्तम् इव ध्यात्वा बाष्पपर्याकुलेक्षणः बभूव संरब्धतरः युगान्त इव पावकः न विषादस्य कालो अयमिति संचिन्त्य राघवः चक्रेषु तुमिलं युद्धं रावणस्य वदे धृतः सर्वयन्त्रेण महता लक्ष्मणं परिवीक्ष्य स ददर्श ततो रामः शक्त्या भिन्नं महा आहवे लक्ष्मणं रुधिर आदिग्धं
सम्पन् सपन्नगम् इव अचलं तामपि प्रहितां शक्तिं रावणेन बलीयसा यत्नतः ते हरिश्रेष्ठाः न शेकुः अवमर्दितुम् अर्दिताश्चैव बाणओगैः ते प्रवेकेन रक्षसां सौमित्रेः सा विनिर्भिद्य प्रविष्टा धरणीतलं तां कराभ्यां परामृश्य रामः शक्तिं भयावहां भवञ्जसमरे क्रुद्धः बलवान् विचकर्ष च तस्य निष्कर्षतः शक्तिं रावणेन बलीयसा शराः सर्वेषु गात्रेषु पातिता मर्मभेदिनः अचिन्तयित्वा तान् बाणान् सम् आश्लिष्य च लक्ष्मणम् अब्रवीच हनुमन्तं सुग्रीवं च महाकविं लक्ष्मणं परिवार्य एवं तिष्ठध्वं वानरोत्तमाः पराक्रमस्य कालो अयं सम्प्राप्तः मे चिर ईप्सितः पापात्मा अयं दशग्रीवः बध्यतां पामनिश्चयः काङ्क्षितं चातकस्य एव घर्मान्ते मेघदर्शनम् अस्मिन् मुहूर्ते न चिरात् सत्यं प्रतिशृणोमि वः रावणम् रामं वा जगत् रक्षत वानराः राज्यनाशं वनेवासं दण्डके परिधावनं वैदेह्याश्च परामर्शः रक्षोभिश्च समागमं प्राप्तं दुःखं महाघोरं क्लेशश्च निरयोपमः अद्य सर्वम् अहं त्यज्ये निहत्वा रावणं रणे यदर्थं वानरं सैन्यं समानीतम् इदं मया सुग्रीवश्च कृतो राज्ये निहत्वा वालिनं रणे यदर्थं सागरः क्रान्तः सेतुबद्धश्च सागरे सो अयम् अद्य रणे पापः चक्षुर्विषयम् आगत्य न अयं जीवितुमर्हति दृष्टिविषस्य इव सर्पस्य मम रावणः यथा वा वैनतेयस्य दृष्टिं प्राप्तो भुजङ्गमः सुखं पश्यत दुर्दर्शः युद्धं वानरपुङ्गवाः आसीनाः पर्वत अग्रेषु मम इदं रावणस्य च अद्य पश्यन्तु रामस्य रामत्वं मम संयुगे त्रयो लोकाः स गन्धर्वाः स देवाः स ऋषिचारणाः अद्य कर्म करिष्यामि यल्लोकाः स चराचराः स देवाः कथयिष्यन्ति यावत् भूमिः धरिष्यति समागम्य सदा लोके यथा युद्धं प्रवर्तितम् एवमुक्त्वा शितैः बाणैः तप्तकाञ्चनभूषणैः आजगान रणे रामः दशग्रीवं समाहितः तथा प्रदीप्तैः नाराजैः मुसलैश्चापि रावणः अभ्यवर्षत् तदा रामं धाराभिरिव तोयदः रावणमुक्तानाम् अन्योन्यम् अभिनिघ्नतां वराणां च शराणां च बभूव तुमलस्वनः विच्छिन्नाश्च विकीर्णाश्च रावणयोः शरा अन्तरिक्षात् प्रदीप्त अग्राः निपेतुः धरणीतले तयोः जातलनिर्घोषः रावणयोः महान् त्रासनः सर्वभूतानां सम्बभूव अद्भुतोपमः स कीर्यमाणः शतजालवृष्टिभिः महात्मना दीप्तधनुष्मता अर्दितः भयात् प्रदुद्राव समेत्य रावणः यथा अनिलेन अभिहतः बलाहकः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 100तमः सर्गः। सीतारामाभ्यां नमः।